नमस्काराः मित्राणि। अद्य अस्माभिः तिङन्तप्रकरणे षष्ठः पाठः प्रारभ्यते। यः पञ्चमे पाठे भूसत्तायाम् इत्येतावत् पर्यन्तस्य ग्रन्थस्य व्याख्या विहिता। दशानां भ्वादिप्रभृतीनां गणानां मध्ये प्रथमो गणः भ्वादिगणः, यस्य प्रथमो धातुः भूधातुः वर्तते। अस्मादेव कारणात् अस्य गणस्य नाम भ्वादिगणः अस्ति। भूः आदिर्येषां ते भ्वादयः। भ्वादीनां गणः भ्वादिगणः। पूर्वम् उक्तमेव भू इति शब्दः महाव्याहृति सूचकतया मंगलार्थः एवं तस्य सत्तायाम् इति अर्थनिर्देशोऽपि परब्रह्मणः स्मारकतया मंगलार्थः वर्तते। अस्मात् सत्ता क्रियावाचकात् भूधातोः वर्तमाने लट् इति सूत्रेण लट् लकारो विधीयते। कदा? यदा क्रिया वर्तमानकालिकी भवति, तस्याः क्रियायाः वाचको धातुर्भवति। अतः सत्तारूप वर्तमानकालिक क्रियावाचकात् भूधातोः लट् इति प्रत्ययः परो भवति। उक्तं पूर्वं वर्तमाने लट् इति सूत्र व्याख्याने धातोः इत्यधिकारः वर्तते। प्रत्ययः परश्च अनयोः सूत्रयोः अधिकारो वर्तते। तस्मात् लट् इति प्रत्ययसंज्ञकः धातोः परः भवति। लटि अकारः टकारश्च उभौ इत्संज्ञकौ स्तः। तयोर्लोपे ल इत्येव अवशिष्यते। स चायं लकारः अत्र कर्तरि अर्थे विहितः। लः कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रेण लकाराः त्रिषु अर्थेषु विहिताः सन्ति कर्तरि कर्मणि भावे च। अत्र प्रथमतया कर्तरि एव लकाराः प्रदर्श्यन्ते। यः अपि उक्तं भावकर्मणोस्तु लकाराणां रूप प्रदर्शनं पश्चात् भावकर्म प्रक्रियायां दर्शयिष्यते। दशसु गणेषु णयन्तादि प्रक्रियासु च कर्तरि अर्थे एव लकाराणां रूपाणि वक्ष्यन्ते। कर्तरि लट् लकारः आगतः, अनुबंधलोपे भू ल इति स्थितिर्जाता। लकारस्य स्थाने तिप् तस् झि सिप् थस् थ मिब् वस् मस् तातां झ थासा थां ध्वम् इड् वहि महिङ् इति सूत्रेण तिवादयः अष्टादश आदेशाः प्राप्ताः। तत्र अष्टादशसु द्वौ विभागौ कृतौ। तङानावात्मनेपदम् इति सूत्रेण तादीनां नवानां प्रत्ययानाम् आत्मनेपदसंज्ञा विहिता। परिशेषात् तिवादीनां नवानां लः परस्मैपदम् इत्यनेन परस्मैपदसंज्ञा अस्ति। ये धातुः अनुदात्तेतः ङितः अथवा स्वरितेतः ङितो वा भवन्ति, तेभ्यो धातुभ्यः परे आत्मनेपदसंज्ञकाः प्रत्ययाः भवन्ति। परन्तु ये धातवः एभ्यः भिन्नाः भवन्ति, अर्थात् न अनुदात्तेतो भवन्ति, न ङितो भवन्ति, न स्वरितेतो भवन्ति, न वा ङितो भवन्ति, तेभ्यः परस्मैपदसंज्ञकाः प्रत्ययाः भवन्ति। अत्र यो धातुः वर्तते भूधातुः स
न अनुदात्तेत अस्ति, न स्वरितेत अस्ति, न वाग्नित अस्ति, न वाञित अस्ति। अत्र तु कोऽपि अनुबंध एव नास्ति। अतः आत्मनेपद निमित्त हीनोऽयं धातुः वर्तते। तस्मात् अस्मात् भू धातोः लस्य स्थाने परस्मैपद संज्ञकाः तिवादयः नव आदेशाः प्राप्ताः। तेषु अपि यदा तिङ् समानाधिकरणः अर्थात तिङ् वाच्य कर्तृकारक वाची अस्मद् शब्दः वाक्ये प्रयुज्यते अथवा अर्थरूपेण स्थास्यति तत्र तु मध्यम पुरुषो भविष्यति। यत्र तिङ् वाच्य कर्तृकारक वाची अस्मद् शब्दः प्रयुक्तो अथवा विवक्षितो भविष्यति तत्र उत्तम पुरुष संज्ञकः लादेशो भविष्यति। यत्र युष्मदस्मद्भ्यां भिन्नः तिङ् वाच्य कारकवाची अस्ति तत्र सह तौ ते इत्यादिषु प्रयोगेषु विवक्षितेषु प्रथम पुरुष संज्ञकाः तिप् तस् झि इत्येते त्रयः प्रत्ययाः भविष्यन्ति। तत्रापि कर्तृगतैकत्व विवक्षायां जातायां प्रथम पुरुषस्य एकवचनं तिप् भविष्यति। कर्तृगत द्वित्व विवक्षायां सत्यां प्रथम पुरुष द्विवचनं तस् भविष्यति। कर्तृगत बहुत्व विवक्षायां प्रथम पुरुष बहुवचनं झि प्रत्ययो भविष्यति आदेश रूपेण। क्रमशः सर्वेषां प्रत्ययानां योजने रूप सिद्धिः इदानीम् आरभ्यते। लकारस्य स्थाने प्रथम पुरुषैक वचन विवक्षायां कः भवति तिः तिप् प्रत्ययः आदेशो भवति। तिपि पकारः अनुबन्धः लोपो भवति ति इति अवशिष्यते। तर्हि भू ति इति स्थितिर्जाता। तदेव लिखितं कर्तृविवक्षायां भूति इति स्थिते। कर्तरि लकारे लट् लकारे आगते सति तस्य लकारस्य स्थाने परस्मैपदे प्रथम पुरुषे तत्रापि एकवचने तिवादेशे अनुबंध लोपे भूति इति स्थितिः जाता। ततः अग्रे किं भविष्यति उच्यते तिङ् षित् सार्वधातुकम्। अनेन सूत्रेण तिपः सार्वधातुक संज्ञा विधीयते। तिङ् षित् सार्वधातुकम् अनेन सूत्रेण किं क्रियते सार्वधातुक संज्ञा क्रियते। केषां तिङां षितां च यथा वृत्तौ उक्तं तिङः षितश्च धात्वधिकारोक्ताः एतत् संज्ञा स्युः। यतो हि धातोः इति अधिकार सूत्रस्य अधिकारे इदं सूत्रं वर्तते अतः अत्र धातोः इति अनुवर्तते। धातोः इत्यस्य अनुवर्तनात् अर्थः क्रियते धात्वधिकारोक्ताः। धातोः इत्यस्य सूत्रस्य अधिकारे उक्ताः के तिङः षितश्च। ये तिङादेशाः लस्य स्थाने संजाताः तिङ् संज्ञकाः तिङ् प्रत्याहार बोध्याः तिवादयः अष्टादश प्रत्ययाः ते सर्वेपि षितश्च षकारः येषाम् इति संज्ञकः वर्तते ते प्रत्ययाश्च सार्वधातुक संज्ञकाः भवन्ति। अत्र धातोः अधिकारे उक्तः लकारः अस्ति तस्य लकारस्य स्थाने आदेशः तिप् अस्ति तस्य तिपः तिङ्त्वात्। तिप् अस्ति तिङ् प्रत्याहार बोध्यः अतः तस्मात् कारणात् तिपः सार्वधातुक संज्ञा भवति। लादेशानां तिवादीनां सर्वेषाम् अष्टादशानां
उत्सर्ग रूपेण सार्वधातुक संज्ञा अनेन सूत्रेण विहिता। तदपवाद रूपेण अग्रे आर्धधातुक संज्ञा अपि कुत्रचित् विधास्यते। अत्र तिप् प्रत्ययस्य सार्वधातुक संज्ञायां कृतायां किं भवति उच्यते कर्तरि शप। कर्तृर्थे सार्वधातुके परे धातोः शप स्यात् इति वृत्तिः। कर्तरि शप इत्यत्र सार्वधातुके यक् इति सूत्रात् सार्वधातुके इति पदम् अनुवर्तमानं भवति। अतः अर्थो भवति कर्तरि अर्थात कर्तरि अर्थे विहितः यह सार्वधातुकः तस्मिन् सार्वधातुके परे धातोः अधिकारात् शप प्रत्ययो भवति। धातोः परः शप प्रत्ययः भवति कदा भवति यदा धातोः परः कर्तरि अर्थे विहितः सार्वधातुक संज्ञकः प्रत्ययः परो भवति। अनेन सूत्रेण धातोः तिवादीनां प्रत्ययानां च मध्ये शप प्रत्ययो विधीयते। एतादृशानां प्रत्ययानां पूर्वाचार्यैः विकरण संज्ञा कृता वर्तते। तया संज्ञया अत्रापि अस्माभिः व्यवहारो विधीयते। शप इति विकरणो वर्तते धातोः तीनां प्रत्ययानां मध्ये विहितत्वात्। कुत्र भवति शप प्रत्ययः? यत्र कर्तरि अर्थे विहितः सार्वधातुक प्रत्ययः परो भवति तत्र धातोः परः शप प्रत्ययो भवति। अत्र कर्तरि अर्थे लकारः आगतः अस्ति, तस्य लकारस्य स्थाने तिवादेशः अस्ति, तस्य सार्वधातुक संज्ञा अस्ति। अतः कर्तरि अर्थे विद्यमानः यः सार्वधातुक प्रत्ययः स कः? तिप् प्रत्ययः। तस्मिन् प्रत्यये परे सति धातोः भूधातोः परः शप प्रत्ययो विधीयते। अनेन सूत्रेण शपि अकार शपि शकार पकारौ इतौ स्तः अकारः अवशिष्यते। शकारस्य इति संज्ञा लशक्व तद्धिते इति सूत्रेण पकारस्य हलन्त्यम् इति सूत्रेण इति संज्ञकयोः तयोः लोपे तस्य लोपः इति सूत्रेण अकारः अवशिष्यते। तर्हि किं रूपं जातं? भू अ ति। एतस्यां स्थितौ अग्रे उच्यते शपवितौ इत्यग्रे सार्वधातुकार्धधातुकयोः अनयोः परयोः इगन्ताङ्गस्य गुणः स्यात्। सार्वधातुकार्धधातुकयोः इति एकपदं सूत्रं वर्तते। सार्वधातुकं च आर्धधातुकं च सार्वधातुकार्धधातुके तयोः सार्वधातुकार्धधातुकयोः सप्तमे द्विवचनं वर्तते अत्र पदे। अत्र इको गुणवृद्धि इति सूत्रात् इकः इति षष्ठ्यन्तं पदम् उपस्थितं भवति। इको गुणवृद्धि इति सूत्रस्य अर्थः गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते। अत्र सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण गुण शब्दात् गुणादेशो विधीयते। एतदपि वक्तव्यम्। अत्र गुणः गुणपदं कुतः आगतम्? मिदेर् गुणः इति सूत्रात् गुणः इत्यस्य अनुवृत्तिरस्ति। अतः अनेन सूत्रेण किं विधीयते? गुणो विधीयते। केन शब्देन? गुणशब्देन। गुणशब्देन गुणादेशस्य विधानं भवति अनेन सूत्रेण। यत्र गुणशब्देन गुणादेशो विधीयते तत्र इको गुणवृद्धि इति परिभाषया षष्ठ्यन्तम् इकः इति पदम् उपतिष्ठते, उपस्थितं भवति।
अत्र इकः इति पदम् उपस्थितं षष्ठ्यन्तम् अंगस्य इति सूत्रस्य अधिकारो वर्तते। अंगस्य इति विशेष्यम्, इकः इति तस्य विशेषणं, विशेषणे तदन्त विधिर्भवति। येन विधिस्तदन्तस्य विशेषणं तदन्तस्य संज्ञा स्यात्। विशेषणं यत् इकः इति तत्र तदन्त विधौ सति इकः इत्यस्य अर्थः इगन्तस्य अंगस्य। इगन्तस्य अंगस्य गुणो भवति। कदा भवति? यदा सार्वधातुकं वा आर्धधातुकं वा परं भवति। सार्वधातुक प्रत्यये आर्धधातुक प्रत्यये वा परे सति पूर्वं यत् इगन्तम् अंगं तस्य इगन्तस्य अंगस्य गुणो भवति। स च भवन् अलोन्त्यस्य इत्यनेन अन्त्यस्य भवति। सार्वधातुक अर्धधातुकयोः इत्यस्य सूत्रस्य अर्थः अवगतः। अनयोः वृत्तौ लिखितम् अनयोः, अनयोः अर्थात् सार्वधातुकार्धधातुकयोः परयोः इगन्ताङ्गस्य गुणः स्यात्। इगन्ताङ्गस्य इति अर्थः कथं संजातः? स व्याख्यातः। गुणः कुतः आगतः? सोऽपि कथितः। विदेर्गुणः इति सूत्रात्। तर्हि एतेन सूत्रेण भू अ ति इति स्थितौ भू इति इगन्तम् अंगम् अस्ति। तस्मात् परः सार्वधातुक प्रत्ययः अस्ति शप्। षित्वात् शपः अपि सार्वधातुक संज्ञा। तिङ्त्वात् तिङः तिपः सार्वधातुक संज्ञा। षित्वात् शपः सार्वधातुक संज्ञा अस्ति। अत्र सार्वधातुकार्धधातुकयोः इति सूत्रे भू अति इति स्थितौ सार्वधातुक पदेन किं ग्राह्यं? शप्। सार्वधातुकं यत् शप् तस्मिन् शपि परे इगन्तं यत् अंगं तत् किं? भू इति। भू इति तस्य अंगस्य अन्त्यस्य उकारस्य स्थाने गुणो भवति। उकारस्य गुणः आन्तरतम्यात् ओकारो भवति। तदा किं रूपं जातं? भो अति। ओकारस्य अवादेशः भवति। वर्ण सम्मेलने भवति इति रूपं सिद्धम्। यथा भवति इति रूपं सिद्धं तथैव प्रथम पुरुषे कर्तृगत द्वित्व विवक्षायां द्विवचने तस् आदेशे लकारस्य स्थाने तसि आदेशे भू तस् इत्यत्र तसः अपि अन्त्यस्य सकारस्य इत्संज्ञा प्राप्ता भवति हलन्त्यम् इति सूत्रेण। परन्तु सा निषिध्यते। केन सूत्रेण निषिध्यते? न विभक्तौ सुष्माः विभक्तिस्थाः तवर्ग सकार मकाराः इतो न भवन्ति। तस् इति विभक्तिरस्ति। विभक्तिश्च सुप्तिङौ विभक्तिसंज्ञौ स्तः। यथा सुपां विभक्तिसंज्ञा वर्तते तथैव तिङाम् अपि विभक्तिसंज्ञा वर्तते। तस् इति प्रत्ययः अस्ति। विभक्तिः विभक्तिस्थत्वात् सकारस्य इत्संज्ञायाः निषेधो जातः। अतः भूतस् इति स्थितौ तथैव तसः सार्वधातुक संज्ञा तिंशित् सार्वधातुकम् इत्यनेन तस्मिन् परे कर्तरि शप् इति शप् विकरणः। शपि परे शपः अपि सार्वधातुक संज्ञा। तस्मिन् परे भू इत्यस्य अंगस्य गुणः उकारस्य ओकारः अतस्य अवादेशः भवतस् इति रूपं संजातं। भवतस् इत्यस्य सुप्तिङन्तं पदम् इत्यनेन पदसंज्ञा पदान्तस्य सकारस्य सजुषो रुः इति सूत्रेण रुत्वं तत्र र इति अवशिष्यते। अतस्य रेफस्य खरावसानयोर्विसर्जनीयः इत्यनेन अवसाने विसर्गादेशो भवति। तेन रूपं सिद्ध्यति
भवतः। तथैव प्रथम पुरुषे कर्तृगत बहुत्व विवक्षायां लकारस्य स्थाने बहुवचन संज्ञकः झि आदेशो भवति। झि आदेशे कृते रूपं जायते भू झि झेः तिङ्त्वात् सार्वधातुक संज्ञा भवति। तिङ्क्षित् सार्वधातुकम् तस्मिन् परे कर्तृर्थे सार्वधातुके परे धातोः शप विकरणो भवति। अनुबंध लोपे अ अवशिष्यते। शपः शित्वात् सार्वधातुक संज्ञा भवति। तस्मिन् परे भू अंगस्य गुणो भवति। अवादेशो भवति। एवं च अवादेशे कृते रूपं जातं भव झि। अस्याम् अवस्थायां झेः झकारस्य अन्तादेशार्थं सूत्रं वर्तते। झोन्तः झः अन्तः पदद्वयं वर्तते। झः इति षष्ठ्येकवचनं। झकारस्य व्यञ्जनमात्रस्य उच्चारणं वर्तते। तस्मात् षष्ठ्येकवचने ङसि झः इति रूपम्। अन्तः इति प्रथमैकवचनान्तम्। झः अर्थात् झकारस्य स्थाने अन्तः इत्येवं रूपः आदेशो भवति। कस्य झकारस्य स्थाने? यस्य कस्यचित् झकारस्य स्थाने तु भवितुं नार्हति। यदि एवं स्यात् तर्हि उज्झिता अत्र उज्झ धातुः वर्तते। तर्हि अस्यापि झकारस्य अन्तादेशो भवेत्। किन्तु तत्र तु सूत्रं न प्रवर्तते। अतः कस्य झकारस्य अन्तादेशो भवति इति विवक्षायाम् उच्यते। इति जिज्ञासायाम् उच्यते झोन्तः प्रत्ययावयवस्य झस्य। यः झकारः प्रत्ययावयव तस्य झकारस्य भवति अन्तादेशः। उज्झिता इत्यत्र झकारः धात्ववयवो वर्तते न तु प्रत्ययावयव। उज्झ धातुः अस्ति। अतः तत्र इदं सूत्रं न प्रवर्तते। कुत्र प्रवर्तते? यत्र झकारः प्रत्ययावयवो भवति। कुतः अयम् अर्थः लब्धः प्रत्ययावयवस्य इति जिज्ञासायां वक्तव्यम्। आयनेयी नीय अढ ख छ घाम प्रत्ययादीनाम् इति सूत्रात् प्रत्ययादीनाम् इति पदात् एकदेशानुवृत्त्या प्रत्यय इति शब्दस्य अनुवृत्तिर्भवति। अत्र संपूर्णस्य पदस्य नास्ति। प्रत्ययादीनाम् इति एकं पदं तस्य पूर्णपदस्य अनुवृत्तिर्नास्ति। अपितु तस्य यः एकदेशः प्रत्यय शब्दः तस्य अनुवृत्तिरस्ति। तच्च षष्ठ्यन्ततया विपरिणम्यते। षष्ठ्यन्ततया विधीयते। तर्हि प्रत्ययस्य इति पदं जातम्। तत्र या षष्ठी सा अवयवावयविभाव संबंधे षष्ठी अस्ति। अतः प्रत्ययस्य अर्थो जातः प्रत्ययावयवः यः झकारः। एवं रूपेण अस्य सूत्रस्य अर्थः संजातः प्रत्ययावयवस्य झस्य। ज्ञातं न? प्रत्यय शब्दानुवृत्त्या तस्य षष्ठ्यन्ततया रूप सिद्धौ रूप ग्रहणे षष्ठ्यन्त रूप ग्रहणे षष्ठ्याश्च अवयवावयविभाव संबंध बोधकत्वेन प्रत्ययस्य इत्यस्य अर्थः संजातः प्रत्ययस्य अवयवः यः झकारः। झकारः अवयवः प्रत्ययः अवयवी तयोः संबन्धः अवयवावयविभावः तस्य संबन्धस्य बोधकः प्रत्ययस्य इत्यत्र विभक्तिः षष्ठी विभक्तिः। एवं च झोन्तः इति सूत्रेण प्रत्ययावयवस्य झकारस्य
अन्तादेशो भवति। अत्र प्रत्ययः अस्ति झिः, तस्य अवयवः अस्ति झकारः, व्यञ्जनमात्रम्। तस्य झकारस्य स्थाने अन्तादेशो भवति। अन्त इत्यत्रापि यह सूत्रे अन्तः इति उक्तं, तत्र यह अन्त शब्दे अन्तिमः अकारः स उच्चारणार्थः, स न आदेशांगम, उच्चारणार्थः अकारः वर्तते। अतः अकारान्तः आदेशो नास्ति, आदेशः अस्ति तकारान्तः। झकारस्य स्थाने अन्त इति तकारान्तः आदेशो भवति। झि इत्यत्र यः झकारः, तस्य अन्तादेशे झि इत्यस्य रूपं भवति अन्ति, अन्त इ अन्ति। एवं च भव अन्ति इति रूपं जातम्। भव इति शब्दस्य यः अन्तः अकारः, अन्ति इति शब्दस्य यः आदिः अकारः, तयोः अकारयोः सवर्ण दीर्घे प्राप्ते तं बाधित्वा अतो गुणः इति सूत्रेण, अतो गुणे इति सूत्रं वर्तते। अतो गुणे इति सूत्रेण पररूपम् एकादेशो भवति। अपदान्तात् अकारात् गुणे परतः पररूपम् एकादेशः स्यात् इति सूत्रस्य अर्थः अस्ति। अत्र अपदान्तः अकारः वर्तते भव इत्यत्र अन्तिमः अकारः। भव इति अत्र पदं नास्ति, पदसंज्ञा तु तिङन्तस्य भवति। तिङन्तं पदम् अस्ति भवन्ति, तत्र अन्ति इति प्रत्ययं विहाय यद् भव इति रूपं तत् पदं नास्ति, अपदम् अस्ति। अतः भव इत्यत्र यः अकारः स अपदान्तः अकारः। तस्य अकारस्य गुणे परतः अन्ति इत्यत्र यः अकारः स गुणसंज्ञकः। ए ओ एते त्रयः वर्णाः सन्ति गुणसंज्ञकाः। तो गुणसंज्ञके अकारे परे तयोः अकारयोः स्थाने पररूपं, परं यद् रूपम् अकारः स एव आदेशो भवति। तर्हि द्वयोः अकारयोः स्थाने अकारादेशे कृते भवन्ति इति रूपसिद्धिः संजाता। अत्र अस्ति कश्चन प्रश्नः, काचन जिज्ञासा। जिज्ञासितुं शक्यते। प्रत्ययादीनाम् इत्यतः प्रत्ययादि इति शब्दस्यैव अनुवृत्तिः कुतो न कृता। प्रत्ययादेः एव झकारस्य अन्तादेशः कुतो न कृतः। एकदेशानुवृत्त्या प्रत्ययस्य इत्यस्यैव अनुवृत्तिः कुतः कृता। यदि प्रत्ययादेः अनुवृत्तिः क्रियेत तर्हि का हानिः। प्रत्ययादेः झकारस्य अन्तादेशो भवति इत्येवमेव अर्थः क्रियताम्। झि इति प्रत्ययः, आत्मनेपदेपि झः इति प्रत्ययः, तस्य आदिः झकारः। झकारः यः अवयवः स आदिरेव अवयवः। झि प्रत्ययेपि झ प्रत्ययेपि उभयत्रापि उभयत्र इदं सूत्रं प्रवर्तते। तत्र उभयत्र झकारः प्रत्ययस्य आदिः अवयवः। अतः प्रत्ययादि शब्दस्यैवानुवृत्त्या अर्थः सिद्ध्यति। किमर्थम् आदि शब्दं विहाय प्रत्ययमात्रस्य अनुवृत्तिः कृता इति जिज्ञासा भवतां मनसि उत्थातुम् अर्हेत्। तर्हि वरम् अस्य जिज्ञासायाः औचित्यं प्रतीयते। जिज्ञासा उचिता न वा? अस्ति उचिता। तर्हि जिज्ञासायाः समाधानं किम्? अस्याः शङ्कायाः समाधानं किम्? किमर्थम् आदिशब्दस्य अनुवृत्तिः न कृता? अत्र उत्तरे वक्तव्यं लोटी लकारे उत्तम पुरुषे नहीं, लोटी लकारे नहीं, लेटी लकारे वेदे
यथा लोटि लकारे उत्तम पुरुषे भवति आडागमः आडुत्तमस्य पिच्च इति सूत्रेण तथैव वेदे लेटि लकारे आडागमो भवति लेटो डाटौ इति सूत्रेण अटच आटच एतौ आगमो भवता। आडागमे कृते सति आट टित्वात् भवति आदि अवयवः झ प्रत्ययस्य आडागमे कृते सति लेटि लकारे सः आकारः भविष्यति झ प्रत्ययस्य आदि अवयवः टित् आदिरवयवो भवति आद्यन्तौ टकितौ इत्यनेन टित् प्रत्ययः यस्य विहितः तस्य आदिर्भवति कित् प्रत्ययः यस्य विहितः तस्य अन्तो भवति। तो लेटो डाटौ इति सूत्रेण लेटः स्थाने आदेशस्य झस्य आडागमे कृते सति प्रत्ययः भविष्यति आझ तस्य आदिः कः आकारः न तु झकारः तर्हि तस्य झकारस्य अन्तादेशो न भविष्यति प्रत्ययादित्वा भावात्। अतः श्रयान्तै इति यद्रूपम् इष्टं वेदे लेटि लकारे तद्रूपं न सिद्ध्येत। अतः तदर्थम् अत्र अस्वरितत्वात् आदि शब्दस्य अनुवृत्तिः नास्ति केवलं प्रत्यय शब्दस्य अनुवृत्तिरस्ति तच्च षष्ठ्यन्ततया विपरिणम्यते तत्र षष्ठी अवयवावयविभाव संबंधे भवति। अतः प्रत्ययावयवः यः झकारः तस्य अन्तादेशः इत्येव सूत्रस्य अर्थः सम्पद्यते तेन सर्वेष्ट सिद्धिर्भवति। अन्तादेशे यः आदिः अकारः स किमर्थम् उच्चारितः इत्यपि जिज्ञासा भवितुम् अर्हति। यदि अकारः उच्चार्यते तदा तेन अकारेण सह पूर्वस्य अकारस्य पररूपं कर्तव्यं भवति। यदि सः अकारः नैव उच्चार्येत आदेशे झस्य अन्तः नकार तकार संयोग रूपः आदेशः आदेशे द्वौ व्यञ्जनौ एव नकारः ततः तकारः एवं आदेशः कर्तव्यः। तदा भव झि इत्यस्यां दशायां झकारस्य स्थाने अन्तादेशे किं रूपं भविष्यति भव अन्ति भवन्ति सिद्धं भवन्ति। अत्र प्रक्रियायां लाघवं जातम् अतो गुणे इति पररूपं न कर्तव्यं भवति सवर्ण दीर्घस्य प्राप्तिः नास्ति तं बाधित्वा अतो गुणे इति पररूपं न कर्तव्यं भवति। अतः लाघवात् अन्तादेशः एव किमर्थं न कृतः इत्यपि आशंका विधातुं शक्यते। तस्य किं समाधानम्? यदि एवं करिष्यते तर्हि यत्र शप विकरणः अस्ति तत्र तु प्रक्रियायां लाघवं भविष्यति इति सिद्धं। किन्तु अकारस्य अनुच्चारणे अदादि प्रकरणे भवन्तः किं करिष्यन्ति? अदादि प्रकरणे तत्र यदि अकारस्य उच्चारणं न करिष्यन्ति तदा कथं रूपं भविष्यति? अदन्ति दुषन्ति अदन्ति इति रूप सिद्धिर्न भविष्यति दुषन्ति इति रूप सिद्धिर् न भविष्यति। द्वेष्टि दुष्टः दुषन्ति अदादौ द्विष झि तत्र तु शपः लुक् भवति लुक् शब्देन शपः लुपो भवति तद्विष झि इत्यस्यां दशायां झकारस्य अन्तादेशे कृते द्विष अन्ति सम्मेलने दुषन्ति एवं अदन्ति विरूपं सिद्धं भवति। यदि अत्र अकारः न उच्चार्येत तदा तद्रूपं कथं सिद्ध्येत? अतः तत्र अकारोच्चारणार्थम् अन्ति इत्यादेशः कृतः अन्त इत्यादेशः कृतः
झे प्रत्ययस्य अन्ति रूपः आदेशः संजातः। एवं प्रथम पुरुषे भवति भवतः भवन्ति इति रूपाणि जातानि। एवं यदा युष्मद् शब्द प्रयोग विवक्षा तिङ्वाच्य कर्तृकारक वाचक रूपेण तदा मध्यम पुरुषे एकत्व विवक्षायाम एक वचने लटः स्थाने शिवादेशे यथा प्रथम पुरुषैक वचने भवति तथा मध्यम पुरुषैक वचने भवसि। एवं मध्यम पुरुष द्विवचने थसादेशे भवथस् इति रूपे संजाते सकारस्य रुत्वे विसर्गे भवथः। एवं मध्यम पुरुष बहुवचने लटः थादेशे भवथ इति रूपम सिद्धम जायते। मध्यम पुरुषे भवसि भवथः भवथ एतानि रूपाणि भवन्ति। यदा तिङ्वाच्य कारक वाचितया अस्मत् शब्द विवक्षा तदा उत्तम पुरुषे एकत्व विवक्षायाम एक वचन संज्ञकः मिप् आदेशो भवति। तत्र अनुबंध लोपे भू मी इति स्थिते में सार्वधातुक संज्ञायाम कर्तरि शप इति शपि विकरणे अनुबंध लोपे शपः षित्वात् सार्वधातुक संज्ञायाम भू अ मी इति स्थितौ शपि परे भू इति इगन्तस्य अंगस्य सार्वधातुकार्धधातुकयोः इत्यनेन गुणे उकारस्य ओकारे अवादेशे भव मी इति स्थितौ। एवं द्विवचने भव वस् इति स्थितौ बहुवचने भव मस् इति स्थितौ। त्रिषु अपि वचनेषु भव मी भव वस् भव मस् इत्यस्याम् अवस्थायां सूत्रं प्रवर्तते अतो दीर्घो यञ्। इदमपि सूत्रम् अंगाधिकारीयं वर्तते। अंगस्य अधिकारे सूत्रम् अस्ति अतः अंगस्य इत्यस्य अनुवृत्तिरस्ति तस्य विशेषणं वर्तते अतः। अत्र अतः इति षष्ठ्येकवचनान्तं दीर्घः प्रथमैकवचनान्तं यञ् सप्तम्येकवचनान्तं यञ् इति विशेषणं वर्तते सार्वधातुके इत्यस्य। अत्र सार्वधातुके इति कुतः आगतम्? इदं तु सप्तमाध्यायस्थं सूत्रं वर्तते अतो दीर्घो यञ्। कर्तरि शप् इति सूत्रं तु तृतीयाध्यायस्थं। तत्र तु सार्वधातुके इति पदम् अनुवर्तते सार्वधातुके यक् इति सूत्रात्। कर्तरि शप् इति सूत्रे सार्वधातुके इति पदस्य अनुवृत्तिरस्ति सार्वधातुके यक् इति सूत्रात्। परन्तु अत्र तु तन्न संभवति यतोहि इदं तु सप्तमाध्यायस्थं सूत्रं। तर्हि अत्र सार्वधातुके इति पदस्य अनुवृत्तिः वक्तव्या तु रुस्तु शम्यमः सार्वधातुके इति सूत्रात्। अस्मात् सूत्रात् तु रुस्तु शम्यमः सार्वधातुके इत्यस्मात् सूत्रात् सार्वधातुके इति पदम् अनुवर्तमानं भवति। सार्वधातुके इति विशेष्यं यञ् इति विशेषणम्। अस्मिन् सूत्रे तदन्त विधिरपि अस्ति तदादि विधिरपि अस्ति। अंगस्य इत्यस्य विशेषणं वर्तते अतः तत्र येन विधिस्तदन्तस्य इति तदन्त विधिरस्ति। अतः अंगस्य अर्थात अदन्तस्य अंगस्य। यञ् सार्वधातुके इत्यस्य विशेषणम् अस्ति यञ्। अत्रापि तदन्त विधिः प्राप्तो भवति किन्तु तं बाधित्वा अत्र तदादि विधिः प्रवर्तते यस्मिन् विधिस्तदादा वल् ग्रहणे। अल् ग्रहणम् अस्ति यञ् इति अल् वर्तते सप्तम्यन्तम् अस्ति यस्मिन् विधिः
सप्तम्यंत ग्रहणम अस्ति सार्वधातुके इति सप्तम्यंतम तस्य विशेषणम ययि इति सप्तम्यंतम। अतः सप्तम्यन्तस्य विशेषणस्य ययि इत्यस्य तदादि विधिर्भवति तदंत विधिं बाधित्वा तेन अर्थो भवति ययादौ सार्वधातुके परनिमित्तम् एतत्। किं भवति अनेन सूत्रेण अतोऽङ्गस्य दीर्घः स्यात् दीर्घ इति सूत्रे वर्तते एव। अतः अङ्गस्य अदन्तस्य अङ्गस्य दीर्घादेशो भवति अलोन्त्यस्य इति परिभाषया अन्त्यस्य भविष्यति। अदन्तस्य अङ्गस्य यत् अन्त्यः अकारः तस्य अकारस्य दीर्घादेशो भवति। कदा भवति? ययादौ सार्वधातुके प्रत्यये परे ययादिः यस्य स ययादिः यवरल यमङण झ भ एते वर्णाः यय प्रत्याहार बोध्याः सन्ति। एतेषु वर्णेषु कश्चन वर्णः आदिः भवति यस्य सार्वधातुक प्रत्ययस्य स सार्वधातुक प्रत्ययः ययादिः। यथा अत्र मिप् प्रत्ययः ययादिः वर्तते मकारः आदिः यस्य ययि मकारः आगतः यमङण वस् प्रत्ययः ययादिः वकारः अपि यय यवरल मस् प्रत्ययः ययादिः। एते त्रयः प्रत्ययाः सार्वधातुक संज्ञकाः सन्त्येव तिंशित् सार्वधातुकम् इत्यनेन तिङ्त्वात्। सार्वधातुकः यः ययादिः प्रत्ययः विप् वस् मस् तस्मिन् प्रत्यये परे यत् अदन्तम् अङ्गम् तत् किम् अदन्तम् अङ्गं किं भव भव इत्यपि अङ्गम् अस्ति। निपि परे वसि परे मसि परे भव इत्यस्यापि अंगसंज्ञा अस्ति। एतदर्थमेव अंगसंज्ञा सूत्रे आदिग्रहणं कृतं वर्तते। अंगसंज्ञा सूत्रम् अस्ति यस्मात् प्रत्यय विधिस्तदादि प्रत्ययंगम तदादि इत्यत्र आदिग्रहणम् एतदर्थमेव कृतं विकरण विशिष्टस्य अंगसंज्ञा विधानार्थम्। यदि आदिग्रहणं न क्रियेत तर्हि अत्र विकरण विशिष्टस्य अंगसंज्ञा कथं स्यात्? यदि एतावदेव उच्येत यस्मात् शब्दात् यः प्रत्ययः विधीयते तस्मिन् प्रत्यये परे तस्य शब्दस्य अंगसंज्ञा भवति। तदा तु यस्मात् भूधातोः यः मिप् प्रत्ययः विहितः तस्मिन् मिपि प्रत्यये परे तस्य भूधातोरेव अंगसंज्ञा स्यात्। अत्र तु मिपि परे पूर्वं वर्तते भव तस्य तु अंगसंज्ञैव न स्यात्। तदा कथं तस्य दीर्घादेशो भवेत्? अतः अत्र इष्टसिद्ध्यर्थमेव तत्र सूत्रे अंगसंज्ञा सूत्रे आदिग्रहणं कृतं तदादि इत्युक्तम्। यस्मात् प्रत्यय विधिस् तत् प्रत्ययंगम इति अनुक्त्वा यस्मात् प्रत्यय विधिस् तदादि प्रत्ययंगम इति उक्तम्। तदादि ग्रहणेन किं भवति? यस्मात् शब्दात् यः प्रत्ययो विधीयते तस्मिन् प्रत्यये परे सति स प्रकृतिभूतः शब्दः आदिः यस्य तदादि इत्यत्र बहुव्रीहिः। तदादि इत्यस्य अर्थः सः प्रकृतिभूतः शब्दः आदिः अवयवः यस्य तत् तदादि। अत्र प्रकृतिभूतः शब्दः कः? भूधातुः। यस्मात् भूधातोः मिप् प्रत्ययो विहितः तस्मिन् मिपि प्रत्यये परे स भूधातुः प्रकृतिभूतः आदिः यस्य। भूधातुः कस्य आदिः? भव इति समुदायस्य। भू अ इत्यस्य आदिः अवयवः भू गुणे अवादेशे भव इति रूपं जातं तस्यापि आदिः अवयवः भू। तो भू इति प्रकृतिभूतः शब्दः आदिः अवयवो यस्य सः कः? भव इति शब्दः। तस्य शब्दस्य अंगसंज्ञा अस्ति तच्च अदन्तम् अंगम् अस्ति। अतः तस्य अदन्तस्य अंगस्य अतो दीर्घो ययि इति सूत्रेण दीर्घादेशो भवति।
कस्य दीर्घो भवति अन्त्यस्य अकारस्य अलन्त्यस्य इति सूत्र परिभाषया। तो अकारस्य दीर्घे भवामि भवावस भवामस उभयत्र सकारयोः ऋत्वे विसर्गे भवावः भवामः इति रूपं जायते। एवं च प्रथम पुरुषे सः भवति तौ भवतः ते भवन्ति मध्यम पुरुषे त्वं भवसि युवां भवतः यूयं भवतः अहं भवामि उत्तम पुरुषे अहं भवामि भवां भवावः वयं भवामः इति त्रिषु अपि पुरुषेषु त्रिषु वचनेषु सर्वाणि रूपाणि एकस्मिन् लकारे साधितानि। ओम शांति शांति शांति।